प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तटाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थे लभते विद्या धनार्थे लभते धनं पुत्रार्थे लभते पुत्रं मोक्षार्थे लभते गतिं जपेत् गणपतिस्तोत्रं शब्दैर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः। अस्य वो ब्रह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः। इति श्री द्वादश गणपतिस्तोत्रं सम्पूर्णम्।